ॐ श्री श्रीमहागणाधिपतये नमः ॐ श्री श्रीमहासरस्वत्यै नमः श्रीललिताष्टोत्तरसतनामावळि ॐ निरजिताचलशृङ्गाग्रमध्यस्थाय नमः ॐ हिमाचलमहावंशपावनायै नमः ॐ शङ्करार्धाङ्गसौन्दर्यशरीराय नमः ॐ लसन्मरकथस्वच्छविग्रहाय नमः ॐ महातिशयसौन्दर्यलावण्यायै नमः ॐ शशाङ्कशेखरप्राणवल्लभायै नमः ॐ सदा पञ्चदशात्मैक्यस्वरूपायै नमः ॐ वज्रमाणिक्यकनकिरीटायै नमः ॐ कस्तूरीतिलकोल्लासिनिटलायै नमः ॐ स्मरेखाङ्कितलसन्मकुटायै नमः ॐ दिकचाम्बोरुहदलोचनाय नमः ॐ सरच्चाम्पेयपुष्पाभनासिकायै नमः ॐ लसत्काञ्चनताटङ्कयुगलायै नमः ॐ मणिदर्पणसम्कासकपोलायै नमः ॐ ताम्बूलपोरितस्मेरवदनाय नमः ॐ सुपक्वदाडिमीबीजरदनाय नमः ॐ कम्बुपोगसमच्छाय कन्दरायै नमः ॐ स्थूलमुक्ताफलोदारसुहाराय नमः ॐ गिरीसबद्धमाङ्गल्यमङ्गलायै नमः ॐ पद्मपासाङ्कुशलसत्कराब्जाय नमः ॐ पद्मकैरवमन्दारसुमालिन्ये नमः ॐ सुवर्णकुम्भयुग्माभसुकुचायै नमः ॐ रमणीयचतुर्बाहुसंयुक्ताय नमः ॐ कनकाङ्गदकेयूरभूषितायै नमः ॐ बृहत्सौवर्णसौन्दर्यवसनाय नमः ॐ बृहन्नितम्बविलसज्जघनायै नमः ॐ सौभाग्यजातश्रृङ्गारमध्यमायै नमः ॐ दिव्यभूषणसन्दोहरञ्जिताय नमः ॐ पारिजातगुणाधिक्यपदाब्जायै नमः ॐ सुपद्मरागसङ्कासचरणाय नमः ॐ कामकोटिमहापद्मपीठस्थायै नमः ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः ॐ सचामरमावाणिविराजितायै नमः ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमः ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः ॐ सेविताये नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलाय नमः ॐ अमृतादिमहाशक्तिसंवृताय नमः ॐ एकातप्रतसाम्राज्यदायिकायै नमः ॐ सनकादिसमाराध्यपादुकाय नमः ॐ देवर्षिभिस्तूयमानवैभवायै नमः ॐ कलसोद्भवदूर्वासपूजितायै नमः ॐ मत्तेभवक्त्र षड्भक्त्रवत्सलायै नमः ॐ चक्रराजमहामन्त्रमध्यवर्चे नमः ॐ चिदग्निकुण्डसम्भूतसुदेहायै नमः ॐ सशाङ्कखण्डसंयुक्तमकुटायै नमः ॐ मत्तहंसवधू मन्दगमनाय नमः ॐ वन्दारुजनसन्दोहवन्दितायै नमः ॐ अन्तर्मुखजनानन्दफलदायै नमः ॐ पतिव्रताङ्गनाभीष्टफलदायी नमः ॐ अव्याजकरुणापूरपूरितायै नमः ॐ नितान्तसच्चिदानन्दसंयुक्तायै नमः ॐ सहस्रसूर्यसंयुक्तप्रकाशायै नमः ॐ रत्नचिन्तामणिगृहमध्यस्थायै नमः ॐ हानिवृद्धिगुणाधिक्यरहितायै नमः ॐ महापद्माटवीमध्यनिवासायै नमः ॐ साक्षी साक्षीभूत्यै नमः ॐ महापापौघपानां विनाशिन्ये नमः ॐ दुष्टभीतिमहाभीतिभञ्जनायै नमः ॐ समस्तदेवधनुजप्रेरकायै नमः ॐ समस्तहृदयाम्भोजनिलयायै नमः ॐ अनाहतमहापद्ममन्दिरायै नमः ॐ सहस्रार सरोजातवासिताये नमः ॐ पुनरावृत्तिरहितपुरस्ताय नमः ॐ वाणीगायत्री सावित्री सन्नुताये नमः ॐ रमाभूमिसुताराध्यपदाब्जाय नमः ॐ लोपामुद्राचितश्रीमच्छरणाय नमः ॐ सहस्ररतिसौन्दर्यशरीराय नमः ॐ भावनामात्रसन्तुष्टहृदयाय नमः ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः ॐ श्रीलोचनकृतोल्लासफलदायै नमः ॐ श्रीसुधाब्धिमणिद्वीपमध्यगायै नमः ॐ दक्षाध्वरविनिर्भेदसाधनाय नमः ॐ श्रीनाथसोदरीभूतशोभितायै नमः ॐ चन्द्रशेखरभक्तातिभञ्जनाय नमः ॐ सर्वोपाविनिर्मुक्तचैतन्याय नमः ॐ नामपारायणाभीष्टफलदायै नमः ॐ सृष्टिस्थितितिरोधानसङ्कल्पायै नमः ॐ श्रीषोडसाक्षरीमन्त्रमध्यगायै नमः ॐ अनाद्यन्तस्वयंभूतदिव्यमोध्ये नमः ॐ भक्तहंसपर्यामुख्यवियोगायै नमः ॐ मातृमण्डलसंयुक्तलितायै नमः ॐ भण्डदैत्यमहासत्त्वनासनाय नमः ॐ क्रूरभण्डशिरच्छेदनिपुणाय नमः ॐ धात्राच्युतसुराधीसुखदायै नमः ॐ चण्डमुण्डनिसुम्भादिखण्डनाय नमः ॐ रक्ताक्षरक्तजिह्वादिशिक्षणायै नमः ॐ महिषासुरदौर्वीर्यनिग्रहाय नमः ॐ अभ्रकेशमहोत्साहकारणायै नमः ॐ महेशयुक्तनटनातत्पराय नमः ॐ निजभर्तृमुखाम्बोजचिन्तनाय नमः ॐ वृषभध्वजविज्ञानभावनाय नमः ॐ जन्ममृत्युजरारोगभञ्जनाय नमः विधेयमुक्तविज्ञानसिद्धिदायै नमः ॐ कामक्रोधादिषड्वर्गनासनाय नमः ॐ राजराजाचितपदसरोजायै नमः ॐ सर्ववेदान्तसंसिद्धसुतत्वाय नमः ॐ श्रीवीरभक्तविज्ञाननिधानाय नमः ॐ अशेषदुष्टधनुजसूदनाय नमः ॐ साक्षात्रीदक्षिणामूर्तिमनोज्ञायै नमः ॐ महिमाये नमः ॐ दक्षप्रजापतिसुतावेषाढ्यायै नमः ॐ सुमभाणेक्षु कोदण्डमण्डितायै नमः ॐ नित्ययौवनमाङ्गल्यमङ्गलायै नमः ॐ महादेवसमायुक्तलीलायै नमः ඕම් මහා දේවර තෞත්සුක්්‍ය මහා දේවයේ නමහා සී ලලිතා අස්ත්‍රෝතර සතනාමාවලි සම්පූර්ණම්. ඕවුම් ශ්‍රීමාත්‍රය නමහා ඔවුන් අනවස්ෙවාය.